इदानीं प्रसन्नाक्षी भगिनी सप्तककाराणाम् अभ्यासं कारयति। प्रश्नाः भूतकाले भवन्ति, उत्तराणि अपि भूतकाले भवन्ति। वयं सावधानेन शृण्मः। भवान् किं लिखितवान्? अहं पुस्तकं लिखितवान्। भवान् किं दत्तवान्? अहं पुस्तकं दत्तवान्। भवान् किं क्रीडितवान्? अहं क्रिकेट् क्रीडितवान्। भवान् किं पीतवान्? अहम् उष्णजलं पीतवान्। भवान् किं खादितवान्? अहम् अन्नं खादितवान्। भवान् किं नीतवान्? अहं पुस्तकं नीतवान्। भवान् किं ज्ञातवान्? अहं वृत्तं ज्ञातवान्। भवान् किं त्यक्तवान्? अहम् असत्यं त्यक्तवान्। भवान् किं पीतवान्? अहं जलं पीतवान्। भवती किं कृतवती? अहं पाकं कृतवती। भवती किं पठितवती? अहं संस्कृतं पठितवती। भवती किं श्रुतवती? अहं वेदं श्रुतवती। भवती किं स्थापितवती? अहम् आसन्दं स्थापितवती। भवती किं खादितवती? अहं रोटिकां खादितवती। भवती किं दत्तवती? अहं करपत्रं दत्तवती। भवती किं त्यक्तवती? अहम् आलस्यं त्यक्तवती। भवती किं लिखितवती? अहं गणितसूत्रं लिखितवती। भवती किं ज्ञातवती? अहं संस्कृतं ज्ञातवती। भवान् सोमवासरे कुत्र गतवान्? अहं सोमवासरे शान्तनगरं गतवान्। भवान् पेटिकां कुत्र स्थापितवान्? अहं पेटिकां प्रकोष्ठे स्थापितवान्। भवान् फलाहारं कुत्र खादितवान्? अहं फलाहारं गृहे खादितवान्। भवान् जलं कुत्र पीतवान्? अहं जलं पाकशालायां पीतवान्। भवान् भोजनं कुत्र खादितवान्? अहं मित्रस्य गृहे भोजनं खादितवान्। भवान् भ्रमणं कुत्र कृतवान्? अहं भ्रमणम् उद्याने कृतवान्। भवान् क्रिकेट् कुत्र क्रीडितवान्? अहं क्रिकेट् क्रीडाङ्गणे क्रीडितवान्। भवान् पुष्पं कुत्र स्थापितवान्? अहं पुष्पं देवमन्दिरे स्थापितवान्। भवान् उत्तरं कुत्र लिखितवान्? अहम् उत्तरं पुस्तके लिखितवान्। भवान् पारायणं कुत्र कृतवान्? अहं पारायणं सभाङ्गणे कृतवान्। भवती सोमवासरे कुत्र गतवती? अहं सोमवासरे श्रीशैलक्षेत्रं गतवती। भवती कुत्र इड्लिकां खादितवती? अहं प्रकोष्ठे इड्लिकां खादितवती। भवती संस्कृतं कुत्र ज्ञातवती? अहं संस्कृतं विद्यालये ज्ञातवती। भवती पुस्तकं कुत्र त्यक्तवती? अहं पुस्तकं ग्रन्थालये त्यक्तवती। भवती गीतं कुत्र श्रुतवती? अहं गीतं काशीक्षेत्रे श्रुतवती। भवती पद्यं कुत्र लिखितवती? अहं पद्यं टिप्पणीपुस्तके लिखितवती। भवती जलं कुत्र पीतवती? अहं जलं पाकशालायां पीतवती। व्यजनं कुत्र अस्ति? व्यजनं तत्र अस्ति। द्वारं कुत्र अस्ति? द्वारं मम दक्षिणतः अस्ति। रामकृष्णमहोदयः कुत्र अस्ति? रामकृष्णमहोदयः मम समीपे अस्ति। विद्यालये कति छात्राः सन्ति? विद्यालये 20 छात्राः सन्ति। गृहे कति जनाः सन्ति? मम गृहे 5 जनाः सन्ति। भवान् कति पद्यानि जानाति? अहं 10 पद्यानि जानामि।
शिवस्य कति नेत्राणि सन्ति? शिवस्य त्रीणि नेत्राणि सन्ति। कति पांडवाः सन्ति? पञ्च। कति वेदाः सन्ति? चत्वारः वेदाः सन्ति। भवतः कति नेत्राणि सन्ति? रावणस्य कति मस्तकानि सन्ति? रावणस्य दश मस्तकानि सन्ति। षण्मुखस्य कति मुखानि सन्ति? षण्मुखस्य षट् मुखानि सन्ति। सप्ताहे कति दिनानि सन्ति? सप्ताहे सप्तदिनानि सन्ति। हस्ते कति अङ्गुल्यः सन्ति? हस्ते पञ्च अङ्गुल्यः सन्ति। भवत्याः गृहे कति जनाः सन्ति? मम गृहे दश जनाः सन्ति। भवती कति भाषाः जानाति? अहं पञ्चभाषाः जानामि। अत्र कति छात्राः सन्ति? अत्र विंशतिछात्राः सन्ति। कति हस्ताः? हस्तद्वयम् अस्ति। भवती कति इड्लिकाः खादति? अहं विंशति इड्लिकाः खादामि। अत्र षड् दीपाः ज्वलन्ति। अत्र कति व्यजनानि सन्ति? अत्र व्यजनद्वयम् अस्ति। भवती कति श्लोकान् जानाति? अहं दश श्लोकान् जानामि।